बालकः वदति संस्कृत भाषा, बालिका वदति अहं वदामि, वयं वदामः, सः वदति, सा वदति, ते वदन्ति, ताः वदन्ति, त्वं वदसि, युयं वदत्, अहं वदामि, वयं वदामः, बालिका वदति, बालकः वदति, रामः वदति, भवान् वदति, भवती वदति, भवन्तः वदन्ति, भवत्यः वदन्ति, प्राचार्य महोदय वदति, दीक्षित महोदय वदति, यादव महोदय वदति, अहं वदामि, वयं वदामः। धन्यवादः। जयतु संस्कृत।